अथ पञ्चमोऽध्यायः। ऋषय ऊचुः वसुना सम्भवः सुत कदिदशापकारणात् गाङ्गेयस्य तदोत्पत्तिः कदिदालो महर्षणे मादाव्यासस्य धर्मज्ञ नाम्ना सत्यवती सदी कथं शन्तनुना प्राप्ता भार्या गन्धवती शुभा तन्ममा चक्ष्वविस्तारं दाशपुत्री कथं व्यथा राज्ञा धर्मवरिष्ठेन संशयं चिन्ति सुव्रता सूत उवाच शन्तनुर्नाम राजर्षिर्मृगया निरतः सदा वनं जगाम निघ्नन् वै मृगांश्च महिषान् रुरून् चत्वार्येव तु वर्षाणि पुत्रेण सख भूपतिः रममाणः सुखं प्राप कुमारेण यदाहरक एकदा विक्षिपन् बाणान् विनिघ्नन् खड्गसुर सूकरान् स कदाचिद्वनं प्राप्तः काळिन्दीं सरितां वरां महीपतिरनिर्देश्य माजीकृद्गन्धमुत्तमं तस्य प्रभवमन्विच्छन् सञ्चचारवनं तदा न मन्दारस्य गन्धोऽयं मृगनाभिमदस्य न चम्बकस्य न मातल्या न केतक्या मनोहरः कुतोऽयमेदि वायुर्वै मम घ्राणविमोहनः इति सञ्चिन्त्यमानोऽसौ बभ्रामवनमण्डलं मोहितो गन्धलोभेन शन्तनुः पावनानुगः सददर्शनदीतीरे संस्थितां चारुदर्शनां शृङ्गारसहितां कान्तां सुस्थितां मलिनाम्बरां दृष्ट्वा तामसितां पाङ्गीं विस्मितत्समहीपतिः अस्या देहस्य गन्धोऽयम् इति सञ्जातनिश्चयः तदद्भुतं रूपमतीव सुन्दरं तदैव गन्धो किल लोकसम्मतः वयश्च तादृङ्नवयौवनं शुभं दृष्ट्वैव राजा किल विस्मितोऽभवत् केयं कुतो वा समुपतागधुना देवाङ्गना वा किमु मानुषी वा गन्धर्वपुत्री किल नागकन्या जाने कथं गन्धवतीं नु कामिनीम् सचिन्त्य चैवं मनसा नृपोऽसौ न निश्चयं पाप तदा तदस्वयं गङ्गां स्मरन् कामवशं गदोद पप्रच्छकान्तां तटसंस्थितां च काशीप्रिये कस्य सुदासि कस्मा इह स्थिता त्वं विजने वरोरु एकाकिनी किं वद चारुनेत्रे विवाहिता वा न विवाहितासि संचाक कामो मराळनेत्रे त्वां वीक्ष्य कान्तां च मनोहरां च ब्रूहि प्रिये यासि चिकीर्षसि त्वं किञ्चेदि सर्वं मम विस्तरेण इत्येव मुक्ता सुदती नृपेण प्रोवाच तं तस्मिदमम्बुजेक्षणा दासस्य पुत्रीं त्वमवैहि जाजन् कन्यां पितुःशासन संस्थितां च तरीमिमां धर्मनिमित्तमेव संवाहयामीव मीहजले नृपन्द्रा पिता गृहे मेद्य गदोऽस्ति कामं सत्यं ब्रवीम्यर्थपदे तवाग्रे इत्येवमुक्त्वा विरराम बाला कामातुरस्तां नृपतिर्बभाषे कुरु प्रवीरं कुरु मां पतिं त्वं व्यधां न गच्छेननु नववनं ते न चास्ति पत्नी मम वै द्वितीया तं धर्मपत्नी भव मे मृगाक्षी दास्योऽस्मि तेऽहं वशगः सदैव मनोभवस्थापयति प्रिये मां गदा प्रिया मां परिहृत्य कान्ता नान्यावृताकं विदुरोऽस्मि कान्दे त्वां वीक्ष्य सर्वावयवातिरम्यां मनोहि जातं विवशं मदीयं श्रुत्वा मृदा स्वादरसं नृपस्य वजोतिरम्यं खलु दाशकन्या उवाच तं सात्विकभावयुक्ता कृत्वादिधैर्यं नृपतिं सुगन्धा यदा तदा जन्मयि तत्तिदैव मन्येकमेतत्तु यदा वचस्ते नास्मि स्वतन्त्रा त्वमवेहि कामं ददापि दामेऽर्थय तं त्वमाशु नैस्वैरिणी हास्म्यमभिदाशपुत्री पितुर्वेकं कद सततं चरामि स चोददादि प्रतिदप्पितामये गृहाणपाणिं वसनास्मि तेकं मनोभवस्त्वां नृप किं दुनोति यदा पुनर्मां नवयौवनां च दुनोति तत्राभिहिरक्षणीया धृति कुलाचर परम्परासु सूत उवाच इत्याकर्ण्यवजस्तस्य नृपदी काममोहितः गदोदाशपतेर्गेकं तस्या याजनहेतवे दृष्ट्वा नृपतिमायान्तं दाशोदी विस्मयं गदः प्रणामं नृपते कृत्वा कृताञ्जलिरभाषद दाश उवाच
दोषोऽस्मि तव भूपाल कृदातोऽहं तवागमे आज्ञां देहि महाराज यदर्थमिह चागमः राजोवाच धर्मपत्नीं करिष्यामि सुधामेदां तवानक त्वया चेदीयते मह्यं सत्यमेतद्ब्रवीमि ते दाश उवाच कन्यारत्नं मदीयं चेत् इत्त्वं यत्त्वं प्रार्थयसे नृप दातव्यं तु प्रदास्यामि न ते द्वयं त्वदेयं कदाचन तस्या पुत्रो महाराज त्वदन्ते पृथिवीपतिः सर्वदा चाभिषेक्तव्यो नान्यः पुत्रस्तवेदि वै सूत उवाच श्रुत्वा वाक्यं तु दाशस्य राजा चिन्तारुरोऽभवत् गाङ्गेयं मनसा कृत्वा नोवाच नृपतिस्तदा कामातुरो गृहं प्राप्त छिन्दाविष्टो महीपतिः न सस्नौ बुबुधे नाद ससुप्ष्वापगृहं गतः छिन्दातुरं तं दृष्ट्वा पुत्रो देवव्रतस्तदा गत्वा पृच्छन् महीपालं ततः सन्तोषकारणं दुर्जयः कोऽस्ति शत्रुस्ते करोमि वशगं तव का चिन्ता नृपदाशूल दूल सत्यं वद नृपोत्तम किं तेन जातेन सुतेन राजन् दुःखं न जानाति न नाशयेद्यक ऋणं गृहीतुं समुपागतोऽसौ प्राग्जन्मं नात्र विचारणोऽस्ति विमुच्य राज्यं रघुनन्दनोऽपि तादाज्ञया दाशरथिस्तु धामः वनं गतं लक्ष्मणजानकीभ्यां सहैव शैलं किल चित्रकूट सदो हरिश्चन्द्र नृपस्य राजन् यो रोहितश्चेति प्रसिद्धनामा क्रीतोदपित्रा विवणोद्यतश्च दासार्पितो विप्रगृहेण तु नूनं तदा जिगर्तस्य सुतो वरिष्ठो नाम्ना शुनशेफ इति प्रसिद्धः क्रीतस्तु पिताप्यदयुपबद्धः सम्मोचितो गाधिसुतेन पश्चात् पित्राज्ञया जामदज्ञेय पूर्वं छिन्नं शिरो माधुरिति प्रसिद्धम् अकार्यम् अप्याचरितं च तेन गुरोरनुज्ञा च गरीयसीकृताम् इदं शरीरं तव भूपतेन क्षमोऽस्मि नूनं वद किं करोम्यहं न शोचनीयं मयि वर्तमानेऽपि असाध्यमर्थं प्रतिपादयाम्यदः प्रभुकीराजं स्तवकास्ति सिन्दा निवारयामृद्यधनुर्गृहीत्वा देहेन मे चेचरितार्थदा वा भवत्वामोक भवदश्चिकीर्षा दिक्तं सुतं यः पितुरीप्सितार्थं क्षमोऽपि सन्न प्रतिपादयेत्स्यः जातेन किं तेन सुतेन कामं पितुर्न चिन्तां हि समुद्धरेद्यः सूत उवाच निशम्येति वचस्तस्य पुत्रस्य शन्दनूर्नृपः लज्जमानस्तु मनसा तमाहत्वरिदं सुखं राजोवाच चिन्ता मे महती पुत्र यस्त्वमेकोऽसि मे सुतः शूरोऽधि बलवान् मानी सङ्ग्रामेष्वपराङ्मुखः एकापत्यस्य मेताद व्यदेदं जीवितं किल मृदे त्वयि मृदे क्वापि किं करोमि निराश्रयः एषा मे महती चिन्ता तेनाद्य दुःखितोऽस्म्यहं नान्या चिन्तास्मि ते पुत्र यां तवाग्रे वदाम्यहम् सूत उवाच तदा कन्यादगाङ्गेयो मन्त्रिवृद्धान पृच्छद न मां वदति भूपालो लज्जयाद्यपर्पिरप्लुतः वित्तवार्तां नृपस्याद्य पुष्ट्वा यूयं विनिश्चयात् सत्यं ब्रुवन्तु मां सर्वं तत्करोमि निराकुलः तच्छ्रुत्वा ते नृपं गत्वा समिज्ञाय च कारणं शशंसुर्वदितार्थस्तु गाङ्गेयस्तद चिन्तयेत् सखितस्तैर्जगामाशु दाशस्य सदनं तदा प्रेमपूर्वामुवाचेदं विनम्रो जाह्नवीसुधः गाङ्गेय उवाच पित्रे देहि सुधां तेद्य प्रार्थयामि सुमध्यमां मादा मे स्तुतः सुतेयं ते दासोऽस्म्यस्य दापरन्तपां दाश उवाच त्वं गृहाण महाभाग पत्नीं कुरु नृपात्मज पुत्रोऽस्य भवेद्राजा वर्तमाने त्वयि दिवै गङ्गेय उवाच मातेयं मम दासेयी राज्यं नैव करो मृगमहं पुत्रोऽस्य सर्वदा राज्यं करिष्यति न संशयः दाश उवाच सत्यं वाक्यं मया ज्ञातं पुत्रस्ते बलवान् भवेत् सोऽपि राज्यं बलानूनं गृह्णीयतीति निश्चयः गाङ्गेय उवाच
नद्दारसङ्ग्रहं नूनं करिष्यामि हि सर्वदा सत्यं मे वचनं तात मया भीष्मं व्रतं कृतं सूत उवाच एवं कृतं प्रतिज्ञां तु निशम्य जीवकः ददौ सत्यवतीं तस्मै राज्ञे सर्वाङ्गशोभनाम् अनेन विधिना तेन वृथा सत्यवती प्रिया न जानाति परं जन्म व्यासस्य नृपसत्तमः इति श्रीदेवी भागवते द्वितीयस्कन्धे पञ्चमोऽध्यायः सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द थैंक यू।